यमुना तटचारी ओम जय श्री कृष्ण हरे। अघवकवकिरोधारक तृणावर्ततारे विधिसुरपतिवदहारी कंसमुक्तिकारी ओम जय श्री कृष्ण हरे। जे समये सरस्वती गुणपावतारे कलकारुद्विस्तारी भक्तविदेहारी ओम जय श्री कृष्ण हरे। ओम नारायण शरणागत अति अघारी पदरज पावनकारी राहत चितारी ओम जय श्री कृष्ण हरे। ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदावसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ओम गङ्गणपत्याय ग्रामस्थ सर्वदेवादेव्यं एषं श्रीकृष्णाय राधाराणीयं एषं हरार्तिकं समर्पयामि हरार्तिकं समर्पयामि हरार्तिकं समर्पयामि हरार्तिकं ते आचमनीयं समर्पयामि। जलेन श्रीकरणं पुष्पेण त्रिवन्धनं पुष्पं गृहीत्वा ধরো ধরো উঠে মারো তো ভাই। দিয়া হবো। ओम यज्ञेन यज्ञमयं धर्माणि ते अनाकं महिमानं प्रसंसयत्र भुवे सर्याचं गिरिरा ओम नानागन्धपुष्पाणि यथा कालो।